विष्णुशर्मा पंचतंत्रे आत्मनः अहितं कार्यं परेभ्यः न कर्तव्यमिति सूचयति। श्रूयतां धर्मसर्वस्वं श्रुत्वा चैव विचार्यताम् आत्मनः प्रतिकूलानि परेषां न समाचरेत्। पदच्छेदः चैव च अधिकम् एव। अन्वयः अर्थः धर्मसर्वस्वं धर्माणां सारांशं श्रूयताम् आकर्ण्यताम् श्रुत्वा एव च आकर्ण्य एव च विचार्यताम् चिन्त्यताम् आत्मनः स्वस्य प्रतिकूलानि विपरीतानि कार्याणि परेषाम् अन्येषां कृते न समाचरेत् न कुर्यात्। सारांशः आत्मनः अनिष्टं कार्यम् अन्येभ्यो न कुर्यात् इति धर्माणां सारांशं श्रद्धया शृणु। श्रुत्वा सम्यक् अवगच्छतु।